गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। इदानीम् अस्माकं योगसूत्र व्याख्यानं भविष्यति, तत्र भवन्तः सर्वे शृण्वन्तु। रघुमहोदय एव व्याख्यानं करिष्यति। श्रीगुरुभ्यो नमः। अद्य अस्माभिः प्रच्छर्दनविदारणाभ्यां वा प्राणस्य इति सूत्रं पठनीयमस्ति। मनसः प्रसन्नता सिद्ध्यर्थं मैत्र्यादिभावनाः प्राग् निर्दिष्टाः। मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातः चित्तप्रसादनम् इति सूत्रेण। यस्य मैत्र्यादिभावनया मनः चित्तं तस्य कृते इतः परं किं कर्तव्यम् इति उच्यते। अथवा मैत्र्यादिभावनया प्रसन्नस्य चित्तस्य स्थित्यर्थम् एकाग्रता सिद्ध्यर्थम् इत्यर्थः। स्थित्यर्थम् उपायाः कथ्यन्ते। मैत्र्यादिभावनाः अनुष्ठिताः, ततः अनन्तरं मनः एकाग्रं जातम् अथवा मनः प्रसन्नं जातं, तादृशस्य मनसः स्थित्युपायः कथ्यते प्रच्छर्दनविधारणाभ्यां वा प्राणस्य इति। नासिकापुटाभ्यां प्राणस्य बहिः स्थापनं यद्वर्तते तत् प्रच्छर्दनशब्देन उच्यते। अनन्तरं बहिः स्थापितस्य वायोः पुनः अन्तस्वीकारः विधारणम् इति पदेन कथ्यते। तथा च प्रच्छर्दनविधारणाभ्याम् इति पदस्य अर्थः सिद्धः। प्रच्छर्दनविधारणाभ्यां वा प्राणस्य अन्तः विद्यमानस्य बहिः स्थापनेन, बहिः विद्यमानस्य प्राणस्य अन्तः आनयनेन च चित्तस्य स्थितिः भवति इति सामान्यः अर्थः। एतावान् सूत्रस्य अर्थः सुलभतया अवगन्तव्यं चेत्, यदा अस्माभिः चित्तस्य एकाग्रता नानुभूयते तदा निधानेन श्वासः अन्तः स्वीक्रियते, वायुः अन्तः स्वीक्रियते, निधानेन बहिः स्थाप्यते। एवं करणेन मनः शान्तं भवति इति स्व अनुभवसिद्धम्। एवमेव यस्य चित्तं प्रसन्नं वर्तते, स्थितिं च प्राप्तुम् इच्छति, तदानीं किं कर्तव्यम् इत्युक्ते प्रच्छर्दनविधारणाभ्यां वा प्राणस्य इति सूत्रमारभ्यते। बहिः विद्यमानस्य प्राणस्य अन्तः निधानेन नयनं कर्तव्यम्, अन्तः विद्यमानस्य च निधानेन बहिः स्थापनं कर्तव्यम्। इतः परम् अग्रिमेण सूत्रेण उपायान्तरम् आह भगवान्। एवं सूत्रं वर्तते। विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी। प्रवृत्तिः उत्पन्ना मनसः स्थितिनिबन्धिनी इति अर्थः। मनसः स्थितिनिबन्धिनी इत्यस्य मनसः स्थितिस्थापिका इति अर्थः। का प्रवृत्तिः? का प्रवृत्तिः? विषयवती प्रवृत्तिः इति कथ्यते। अयम् अभिप्रायः वर्तते। नासिकाग्रभागे चित्तस्य स्थापनं कर्तव्यम्। यदा चित्तस्य स्थापनं क्रियते, चित्तस्य स्थापनमिति सामान्यभाषया कथ्यते, संयमः इति योगभाषया कथ्यते। नासिकाग्रभागे चित्तस्य संयमात् दिव्यगन्धज्ञानं, दिव्यगन्धसाक्षात्कारः भवति, गन्धसाक्षात्कारो भवति। एवमेव यदा जिह्वाग्रभागे स्थापनं क्रियते तदानीं दिव्यरस साक्षात्कारः जायते। एवं तत्तस्थाने स्थापनेन तत्तद् विषय साक्षात्कारो जायते। एवं साक्षात्कारेण स्थूलेषु विषयेषु एकाग्रता चित्तस्य सिद्ध्यति। स्थूलविषयेषु एकाग्रता सिद्ध्यनन्तरं
सूक्ष्मविषयेषु अपि एकाग्रता सिद्ध्यति। तदाह भगवान् विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी इति। अग्रे अस्ति वीतरागविषयं वा चित्तम् इति। अत्र उपायान्तरं कथयन्ति महर्षयः। वीतरागविषयं वा चित्तम् इति। व्यासादयः अनेके महर्षयः आसन्। तेषां मनसि रागादिकं नास्ति। विगतः रागः येभ्यः ते वीतरागाः इति समासः प्रदर्शनीयः, विग्रहः प्रदर्शनीयः। वीतरागविषयं वा चित्तम् इति सूत्रं सम्पूर्णं वर्तते। येषां चित्तं रागरहितं वर्तते तेषां चित्ते अस्माभिः चित्तं स्थापनीयम् इति अभिप्रायः। इदं मया सामान्यतया उक्तं। यदि योगभाषया वक्तव्यं तर्हि वीतरागं यत् चित्तं, यस्मात् चित्तात् रागाः गताः सन्ति तच्चित्तं वीतरागचित्तं, तद्विषयं तत्र धार्यमाणं योगिनः चित्तं स्थितिपदं लभते, एकाग्रं भवति इत्यर्थः। सामान्यतया पूर्वोक्तवद् वक्तव्यं चेत् इदानीं व्यासमहर्षिः वर्तते। व्यासमहर्षेः चित्तम् एकाग्रं वर्तते, ततः रागादयः अपगताः सन्ति। तस्मिन् मया मम चित्तं स्थाप्यते चेत् तदानीं ममापि चित्तं स्थितिपदं लभते इति एवं रूपेण अर्थः। वीतरागविषयं वा चित्तम्। अग्रे उपायान्तरं कथयन्ति स्वप्ननिद्रा ज्ञानालम्बनं वा इति। स्वप्नः अथवा निद्रा। ततः कश्चित् उत्तिष्ठति। उत्थानवेलायां भगवतः स्मरणं जायते, अथवा यदा स्वप्ने आसीत् तदानीं भगवतः दर्शनं जायते। स्वप्ने भगवान् दृष्टः, रामः दृष्टः, कृष्णः दृष्टः। इतः परं किं कर्तव्यम्? उत्थानाद् ऊर्ध्वम् अन्यत् किमपि कार्यं नैव कर्तव्यमस्ति। स्वप्ने यः भगवान् दृष्टः अस्ति तस्य एव पुनः पुनः आलोचनं कर्तव्यं, तद्विषये एव पुनः पुनः चिन्तनं कर्तव्यम्। इदम् आह भगवान् स्वप्ननिद्रा ज्ञानालम्बनं वा। स्वप्ने भगवतः मूर्तिः अस्माभिः दृष्टा, ततः अनन्तरम् उत्थानात् ऊर्ध्वम् इति अर्थः। ततः अनन्तरम् उत्थानात् ऊर्ध्वं प्रबुद्धः चित्तं तस्मिन्नेव स्थापयेत्, तदानीं मनः स्थितिपदं लभते। तदेव उक्तं स्वप्ननिद्रा ज्ञानालम्बनं वा। स्वप्ननिद्रा ज्ञानालम्बनं वा चित्तं स्थितिपदं लभते इति अन्ततो गत्वा अर्थः। इतोपि उपायान्तरम् आह भगवान् यथाभिमतध्यानाद्वा। एवं अनेकानि साधनानि उक्त्वा अन्ते सुलभम्, अत्यन्तं सुलभं साधनम् आह भगवान् अनेन सूत्रेण। शिवः, रामः, कृष्णः इत्येवं रूपेण अनेकाः इष्टदेवताः सन्ति। याः इष्टदेवताः सन्ति तासां स्मरणं कुर्वन्तु, तासां ध्यानं कुर्वन्तु, ततः अपि अस्माकं चित्तं स्थितिपदं प्राप्तुं शक्नोति इति अभिप्रायेण आह यथाभिमतध्यानाद्वा। यथाभिमतध्यानाद्वा, यथा इष्टम् अस्माभिः यः देवः इष्यते तस्यैव देवस्य ध्यानात् अपि मनः स्थितिपदं लभते। तदुक्तं यथाभिमतध्यानाद्वा इति। एवं अनेकैः सूत्रैः यस्य चित्तस्य एकाग्रता संपादनीया अस्ति तस्य चित्तस्य कृते उपायान् आह भगवान्। एतावत् अहं निरूप्य विरमामि। धन्यवादाः।